ब्रह्मविद्यापञ्चकं नित्यानित्यविवेको हि नितरां निर्वेदमापाद्य सद् विद्वानत्र समाधिषट्कलसितः स्यान्मुक्तिकामो भुवि पश्चाद्ब्रह्मविदुत्तमं प्रणतिसेवाद्यै प्रसन्नं गुरुं पृच्छेत्कोऽहमिदं कुतो जगदिति स्वामिन् वद त्वं प्रभो। त्वं हि ब्रह्म न चेद्रियाणि न मनो बुद्धिर्न चित्तं वपुः प्राणाहङ्कृतयोऽन्यद व्यसद विद्याकल्पितं स्वात्मनि सर्वं दृश्यतया जडं जगदितं त्वत्तः परं नान्यतो जातं न स्वत एव भाति मृगतृष्णाभं दरीदृश्यतां व्याप्तं येन चराचरं घटशरावादिव मृत्सत्तया यस्यान्तः स्फुरितं यदात्मकमिदं जातं यतो वर्तते यस्मिन् यत् प्रलयेऽपि सद्वनमजं सर्वं यदन्वेति तत् सत्यं विद्यमृताय निर्मलधियो यस्मै नमस्कुर्वते। सृन्दे त्वं प्रकृतेरनुप्रविशति येयं यया धार्यते प्राणीति प्रविविक्तबुद्बहिरहं प्राज्ञः सुषुप्तौ यतः यस्यामात्मकला स्फुरत्यहमिति प्रत्यन्तरङ्गं जनैर्यस्यै स्वस्ति समर्थ्यते प्रतिपदा पूर्णा शृणु त्वं हि सा प्रज्ञानं त्वहमस्मि तत्त्वमसि तद् ब्रह्मायमात्मेति संगायन् विप्रचर प्रशान्तमनसा त्वं ब्रह्मबोधोदयात् प्रारब्धं क्व नु सञ्चितं तव किमागामि क्व कर्माप्यसत् त्वय्यध्यस्तमतोऽखिलं त्वमसि सच्चिन्मात्रमेकं विभुः।